प्यारे भक्तों, आज मंगलवार का दिन सभी भक्तों के लिए बेहद खास है, क्योंकि आज उत्पन्ना एकादशी का वह शुभ दिन है जो साल भर में केवल एक बार आती है। यह एकादशी अपने साथ अनेकों खुशियां लेकर आती हैं। जो व्यक्ति अपने जीवन में इस एकादशी के दिन किसी भी प्रकार की मनोकामना भगवान से मांगते हैं वह तुरंत प्राप्त होती है। ऐसा माना जाता है कि जो व्यक्ति उत्पन्ना एकादशी के दिन मंत्रों का जाप करते हैं उन्हें विशेष प्रकार के फल उसी दिन प्राप्त हो जाते हैं। यदि आप अपने जीवन में पैसों की कमी के कारण परेशान हैं, जीवन में कुछ भी अच्छा नहीं चल रहा, परिवार में कलेश बने रहते हैं, सुख शांति समृद्धि यह सब कुछ प्राप्त नहीं हो पा रही, तो आज उत्पन्ना एकादशी पर पूजा के समय छोटे से मंत्र का जाप करें जो हम आपको सुनाने वाले हैं। इस मंत्र का जाप करते ही आर्थिक तंगी से मुक्ति मिलेगी। धार्मिक मत है कि एकादशी व्रत करने से साधक पर भगवान विष्णु की विशेष कृपा बरसती है। उनकी कृपा से साधक की हर मनोकामना पूरी होती है, साथ ही मृत्यु उपरांत उच्च लोक की प्राप्ति होती है। इस मंत्र का आपको मात्र 108 बार जाप करना है। जब आप इस मंत्र का 108 बार जाप करेंगे तो आपको यह सभी लाभ तुरंत प्राप्त होंगे। लेकिन आज के दिन यदि किसी कारण से इस मंत्र का जाप नहीं कर सकते तो प्यारे भक्तों, इस मंत्र का मात्र 108 बार श्रवण करने से भी आपको वही लाभ मिलेगा जो मंत्र को जाप करने से मिलता है। तो चलिए इस मंत्र की शुरुआत करते हैं। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपारधन प्राप्तिरस्तु। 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 मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम पार्धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिभ्यां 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 पूर्य मम पार्धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार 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 प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां। पूर्य मम पार्धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां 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 पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम पार्धन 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 प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम अपार धन प्राप्तिरस्तु। मम सर्वमनोकामना एकादश्यं पूर्णिम्भ्यां पूर्य मम पार्धन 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 प्राप्तिरस्तु।